Gurupyo Namaha. Welcome to your Divine Prayers channel. Let's chant together Sanskrit sloka with ease. For beginners who want to learn to chant this sloka can go through the link given in the description box. Today we will chant Sriman Narayaniyam, composed by Melpattur Narayana Bhattadri, who was a great devotee and scholar from Guruvayur, Kerala. Chanting Narayaniyam is believed to provide benefits like deepened spiritual connection with Lord Vishnu, reduced stress, improved mental well-being, a sense of peace and contentment, potential healing from physical ailments, and overall spiritual growth due to the devotional nature of the text, which narrates stories and praises of Lord Vishnu. Trutiyam Dasakam, that is the perfect devotee. Patanto namani pramadabharasindau nipatitaha smaranto rupam te varadakatayanto gunakataha charanto ye bhaktaha tvayi kalu ramante paramamoon aham dhanyan manye samadhigata sarvabhilashitan. गदक्लिष्टं कष्टं तव चरणसेवा रसभरेऽपि अनाशक्तं चित्तं भवति बत विष्णो कुरु दयां भवत्पादाम्बोजस्मरणरसिको नामनिवहान् अहं गायं गायं कुहचन विवत्स्यामि विजने कृपा ते जाता चेत् किमिव नहि लभ्यं तनुभृतां मदीयक्लेशौगप्रशमनदशा नाम कियती न के लोकेऽस्मिन् अनिशमयि शोकाभिरहिताः भवद्भक्ताः मुक्ताः सुखगतिम् असक्ताः विदधते मुनिप्रौढाः रूढाः जगति खलु गूढात्मगतयः भवत्पादाम्बोजस्मरणविरुजो नारदमुखाः चरन्ति ईशस्वैरं सततपरिनिर्भातपरचित् सदानन्दाद्वैतप्रसरपरिमग्नाः किमपरम् भवद्भक्तिः स्वीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौगं न खलु हृदि सन्देहकनिका न चेत् व्यासस्योक्तिः तव च वचनं नैगमवचः भवेत् मिथ्यारत्या पुरुषवचनप्रायम् अखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमपि आरूढा चेत् अखिलपरितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलन् महानन्दाद्वैतं दिशति किमतः प्रार्थ्यम् अपरम् विधूय क्लेशान् मे कुरु चरणयुग्मं धृतरसं भवत्क्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमथ ते पादतुलसी परिघ्राणे घ्राणं श्रवणमपि ते चारुचरिते प्रभूतादिव्याधिप्रसवचलिते मामकहृदि त्वदीयं तद्रूपं परमसुखचिद्रूपम् उदीयात्
उदञ्चद्रोमाञ्चः गलितबहुहर्षा शुनिवहः यथा विस्मर्यासं दुरुपशमपीडा परिभवान् मरुद्गेहादीश त्वयि खलु पराचोऽपि सुखिनः भवत्स्नेही सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूद्वरद गतभारं प्रशमयन् भवद्भक्तोत्तंसं झटिति कुरु मां कंसदमन किमुक्तैर्भूयोभिः तव हि करुणा यावदुदीयात् अहं तावद्देव प्रहितविविधार्थप्रलपितः पुरः क्लुप्ते पादे वरद तव नेष्यामि दिवसान् यदा शक्तिव्यक्तं नतिनुति निषेवाः विरचयन् ॐ तत्सदिति श्रीमन्नारायणीये तृतीयं दशकं समाप्तम् यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव श्रीकृष्ण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व श्रीकृष्ण अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष श्रीकृष्ण. Let's chant together Hare Krishna Mahamantra 3 times for the welfare of all living beings. Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare Hare. Hope you could follow along with me in chanting this sloka. More in queue. If you enjoyed this video, please like, share and click on the bell icon to subscribe and show your support.